व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य विचारः चलति। अधुना अन्तादिवच्च इति सूत्रस्य व्याख्यानमपि जायमानं वर्तते। तत्र पूर्वदिने अन्तादिवच्च इति सूत्रे चर्चा सञ्जाता यत् अन्तादिवच्च इति सूत्रस्य किं प्रयोजनं वर्तते। तत्र भगवता भाष्यकारेण प्रतिपादितं यत् समुदायस्य यदा आदेशवचनं भवति तदा तत्र कार्यविधानार्थम् अन्तादिवच्च इति सूत्रम् आवश्यकं वर्तते। तेन तत्र यदा पूर्वभागस्य किमपि करणीयं भवति यथा परभागस्य किमपि करणीयं भवति तदा तत्र अन्तादिवच्च सूत्रेण पूर्वान्तवद्भावेन तत्र उत्तरभागे तत्र परादिवद्भावेन कार्यं प्रवर्तते इति कथितं वर्तते। तस्य विषये भगवता भाष्यकारेण प्रतिपादितं तत्र यस्यान्तादिवत् तन्निर्देशः, अर्थात् तत्र यस्य अन्तादिवत् भावः भविष्यते तन्निर्देशः कर्तव्यः। अस्य अन्तवद् भवति, अस्य आदिवद् भवति। एतस्य ज्ञानम् एतत्सूत्रं विना न भवितुमर्हति। तद्रीत्या अत्र एतस्य सूत्रस्य स्वीकारे न कश्चन दोषः। अतएव अत्र समाधानम् अत्र कथितं यत् समाधान तत्र सिद्धं तु पूर्वपराधिकारात् सिद्धमेतत् पूर्वपराधिकारात् पूर्वपरयोः इति वर्तते। पूर्वस्य कार्यं प्रति अन्तवद् भवति, परस्य कार्यं प्रति आदिवद् भवति। एतदर्थम् अत्र अन्तादिवच्च इति सूत्रं विहितं वर्तते। अत्रैव पुनः विचारः भवति, जिज्ञासा वर्तते। यत्र उभयम् आश्रियते तत्र किं करणीयम्? किं तत्र पूर्वस्यान्तवद्भावः भवति, आहोषित परस्य आदिवद्भावः भवति। किं करणीयं तत्र इति प्रश्नः जायते। तदा भाष्यकारः प्रतिपादयति वस्तुतः यत्र उभयतः आश्रयणं भवति तत्र अन्तादिवत् भावः न भवति। उभयतः श्रयणे नान्तादिवत् इति भगवता भाष्यकारेण प्रतिपादितं। तत्र प्रश्नः भवति, उभयतः श्रयणे नान्तादिवत् इति यद् वाक्यं भवता अत्र उच्चरितं तत् सूत्रे वक्तव्यं वा आश्रयणीयं वा? समादधाति भाष्यकारः नहि, तस्य कथनस्य पृथक्तया आवश्यकता नास्ति। तर्हि पुनः प्रश्नः भवति, कथम् अनुच्यमानं गंस्यते? यदा तद्वाक्यं नाङ्गीक्रियते नोच्चार्यते तर्हि यत् अनुच्यमानं वर्तते तस्य ज्ञानं कथं स्यात्? कथम् अनुच्यमानं गंस्यते? भाष्यकारः
कथयति लोके यह व्यवहारः प्रसिद्धः तत्र शास्त्रेपि लोक व्यवहारेणैव निर्णयः करणीयः। यत्र च शास्त्रं नास्ति लौकिक उदाहरणं किमपि नास्ति तदा शास्त्रेण निर्णयः करणीयः। अत्र उभयतः श्राणे नान्तादिवत् इति यद्यपि किंचित वाक्यम् अत्र नांगीकरणीयम् अन्यथा किं स्यात् गौरवं स्यात् उच्चारणकृत गौरवं स्यात् अर्थमात्रा लाघवेन पुत्रो सम्मन्यन्ते वैयाकरणाः। तर्हि एतस्य महावाक्यस्य परिकल्पने अतीव गौरवं स्यात् इति कृत्वा न हि वक्तव्यम्। तर्हि अनुच्यमानं कथं गच्छते लौकिको दृष्टान्तः तद्यथा लोके द्वयोः तुल्यबलयोः एकः प्रेष्यः भवति स तयोः पर्यायेण कार्यं करोति। यदा तु तम उभौ युगपत् प्रेषयतः नाना दिक्षु च कार्ये भवतः तत्र यद्यसौ अविरोधार्थी भवति उभयोर्न करोति। किं पुनः कारण उभयोः न करोति यौगपद्या संभवात् न यौगपद्येन संभवः इति भाष्यग्रन्थः। भाष्यग्रन्थः वर्तते अयं लौकिकः एकः दृष्टान्तः वर्तते। यथा कश्चन एकः सेवकः तस्य द्वौ स्वामिनौ वर्तेते द्वौ अपि तुल्यबलौ न कश्चन अवरः उभयोः। अस्याम् अवस्थायां यदा सः सेवकः एकः प्रेष्यो भवति तदा स तयोः पर्यायेण कार्यं करोति। पूर्वं प्रथम अज्ञापितुः कार्यं करोति अनन्तरं द्वितीय आज्ञापयितुः कार्यं करोति। किन्तु यदा एवं भवति यदा तु तौ उभौ युगपत् प्रेषयतः उभौ अपि स्वामिनौ एकस्मिन्नेव काले प्रेषयतः तत्रापि अपरो अपि कश्चन हेतुः वर्तते यत् कार्यं वर्तते उभयोः तत् कार्यं भिन्ने भिन्ने क्षेत्रे वर्तते अर्थात पृथक पृथक दिशि तत् कार्यं वर्तते नाना दिक्षु च कार्ये भवतः। तत्र किं भवति तत्र यदि असौ अविरोधार्थी इत्युक्ते यदा कस्यचित् कार्यं करोति कस्यचित् न करोति तर्हि यस्य कार्यं न करोति सः क्रुद्धः स्यात् तेन सह तस्य विरोधः स्यात्। अनया रीत्या यदा कयोरपि कार्यं न करोति तर्हि न हि विरोधः भवति। कथयिष्यति एकस्मिन्नेव काले अहम् उभयोः कार्यं न कर्तुमर्हामि इति वदिष्यति तत्र विरोधः न स्यात्। अतएव तत्र भाष्यकारः कथयति यदा तौ युगपत् प्रेषयतः नाना दिक्षु च कार्ये भवतः तत्र यदि असौ अविरोधार्थी विरोधं न वाञ्छति कयोः तदा उभयोर्न करोति उभयोः कार्यं न करोति। किं पुनः कारणम् उभयोः न करोति एकस्य तु कुर्यात् पुनः अनन्तरं द्वितीयस्यापि कुर्यात् तदा उच्यते यौगपद्या संभवात्। एकस्मिन्नेव काले भिन्न क्षेत्रे तौ उभौ अपि कार्यम् आदिशतः तर्हि सः तत्कार्यम् एककालावच्छेदेन नाना दिक्षु च कार्ये अत्र यौगपद्या संभवात्
तत्कार्यं न करोति। नास्ति योगोपद्येन संभवः कार्यम्। अत्र विषये उभयतः आश्रयणे नान्तादिवत् इति प्रतीकमादाय अत्र कैयटः कथयति यथा एर्लिंग इति ह्रस्वत्वम् उर्सर्गात् परस्य विधीयमानम् अतीयात् परियात् इत्यादौ न भवति। एतेर्लिंग इति ह्रस्वत्वम् उपसर्गात् परस्य विधीयमानम् अतीयात् परियात् इत्यादौ न भवति। तथा हि अन्तादि शब्दावयव विशेषवाचिनौ तत्र यदि पूर्वं प्रति अवयव बुद्ध्या एकादेशः श्रियते तदा तस्यैव परं प्रति कथम आदिवत् भावः स्यात्। एवं परं प्रति आदिवत्वे पूर्वं प्रति अन्तवत् भावः न स्यात्। एकस्य उभयापेक्षा पारत्यन्त्र विरोधात् इति रीत्या अत्र कार्यमर्थात् अन्तादिवच् इति सूत्रस्य प्रवृत्तिर्नैव जायते। अत्रैव नागेशोऽपि पारत्यन्त्र विरोधात् इति विषये लिखति पूर्वपर शब्दाभ्याम अन्तादि शब्दाभ्याम च विरोधस्य पुरस्फूर्तिकत्वात् इति भावः। अतएव स्थानियोद्भावे उभयतः स्थानियोद्भावः उभयतः आश्रयणेति उभयतः आश्रयणेति अन्तादिवद्भावः भवति। अतएव पलायते इत्यादौ उपसर्गस्यायतो इति लत्व सिद्धिः इत्यष्टमे भाष्ये उक्तम्। ननु वतिघटित वाक्येन आरोप मात्रं बोध्यते। कार्यनिर्वाहाय आरोपित पूर्वान्तत्वपरादित्वयोः न विरोधः इति चेत् न अर्थात विरोधः न भवति तत्कार्यं भवितुमर्हति। तदा उच्यते विरुद्ध विषयारोपयो युगपत् संभवस्य युगपद असंभवः इत्याशयात्। अर्थात कार्यनिर्वाहाय आरोपित पूर्वान्तवत् परादिवत्वयोः विरोधः न भवति इति कश्चन कथयति। तदा उच्यते विरुद्ध विषयारोपयोः युगपत् असंभवः। विरुद्ध विषयारोपयोः एक कालावच्छेदेन संभवः नास्ति। तस्माद् हेतोः किं करणीयम् अत्र। तदा उच्यते अत्र नागेशः वस्तुतः इत्यादिना वस्तुतः शास्त्रस्य आहार्यारोपमात्रपरत्वेन आहार्यारोपः भवति। अर्थात आहार्यारोपः कः कथ्यते। आहार्यारोपः भवति बाध समानकालिकं ज्ञानं तत्र बाधोऽपि वर्तते तादृश आरोपी वर्तते। तो बाध समकालिकं ज्ञानम् आहार्य ज्ञानं तत्र उच्यते। अतएव आहार्यारोपः। जानाति अयं ब्राह्मणः नास्ति तथापि तत्र ब्राह्मणत्वारोपः भवति। अब्राह्मणे ब्राह्मणत्वारोपः इति। अयं जानाति अयम् अब्राह्मणः तथापि तत्र ब्राह्मणत्वारोपं विधाय कार्यं विदधाति। तो शास्त्रस्य आहार्यारोप मात्र परत्वेन तस्य च विरुद्ध विषयस्यापि संभवेन तर्हि विरुद्ध विषयस्यापि संभवः भवति। अथ यत्र उभयम् इत्यादि भाष्यम् एकदेशयुक्तिः। अतः एतद् भाष्यं यद् वर्तते यत्रोभयम् आश्रियते किं तत्र अत्र यत् कार्ये अथ यत्रोभयम् इत्यादि यद् भाष्यं तत् एकदेशी भाष्यं वर्तते। कैयुक्तोक्ताहरणस्य प्रकारान्तरेण सिद्धेरग्रे वक्ष्यमाणतया नैतदर्थस्य फलम् एवं रूपेण भाष्यकारस्य विषये अत्र किञ्चित् भिन्नतया उक्तवान् नागेशभट्टः। यद्यपि अत्र उभयताश्रयणे इति रीत्या
यादृशं समाधानमत्र कथितं भगवता भाष्यकारेण अच तद्व्याख्यात्रा कैयटेन तत्र कश्चन दोषः नैव प्रतीयते, अतः विरुद्ध विषयारोपयो युगपद अत्र संभवः इत्याशयात् इत्यत् कथनं वर्तते नागेशस्य। तत्तु उचितमस्ति, किन्तु वस्तुतः शास्त्रस्य आहार्यारोप परत्वेन तस्य च विरुद्ध विषयस्याव संभवेन अथ यत्रो इत्यादि भाष्यद्वेषिः अत्र यतो हि तत्र आहार्यारोपः तत्रैव भवति, यत्र लक्ष्य सिद्धये तादृशम् आवश्यकं वर्तते, नो चेत् न भवति। अस्माद्धेतोः लक्ष्य सिद्धेरेव हेतोः सत्त्वात् सर्वत्र तथा आचरणीयं भवितुमर्हति इति न इति कृत्वा अत्र नागेशकथनं तथा अत्र तर्कसम्मतं यद्यपि वर्तते तथापि अत्र व्यवहारसम्मतं न भवितुमर्हति इति कृत्वा नागेशकथनस्य अपेक्षया कैयटस्य कथनम् अधिकं तर्कसङ्गतं वर्तते इति वक्तुं शक्यते। अथ अन्तवत्वे कानि प्रयोजनानि। अधुना तत्र विषयः उत्थापितः आसीत् यत् एतस्य सूत्रस्य का आवश्यकता, तद्विषये समाधानं दत्तं यत् आदिवद्भावाय परादिवद्भावाय अन्तवद्भावाय एतत् सूत्रम् आवश्यकं वर्तते लक्ष्यसिद्धये। अत्र प्रश्नः भवति, भवान् अन्तवदास्ति चेत् तर्हि अन्तवत्ते कानि प्रयोजनानि सन्ति, यदर्थम् अन्तवद्भावः अङ्गीक्रियते तद्विषये उच्यते। अन्तवत्ते प्रयोजनं बहुच पूर्वपदात् टज् विधाने। अन्तवत्तस्य प्रयोजनं वर्तते बहुच पूर्वात् ठच् प्रत्ययस्य विधान समये तस्य प्रयोजनं वर्तते। कीदृशं प्रयोजनं वर्तते? यदा अत्र प्रयोगः अत्र दत्तः वर्तते, द्वादशान्यिकः इति प्रयोगः। द्वादशान्यानि कर्माणि अध्ययने प्रवृत्तानि इति विग्रहे तहितार्थोत्तरपदसमाहारे च इति सूत्रेण अत्र समासः भवति। अत्र पूर्वत्रयोः पदयोः अत्र एकादेशः पूर्वस्य अन्तवद् भवति, यथा शक्येत कर्तुं बहुच पूर्वात् ठच् भवति। तो अत्र यत् प्रयोजनं दत्तम् अन्तवत्ते बहु पूर्वात् ठज् विधाने प्रयोजनं वर्तते। द्वादशान्निकः इति अत्र प्रयोगः जायते। द्वादशान्यानि कर्माणि अध्ययने प्रवृत्तानि अस्य इति विग्रहे तहितार्थोत्तरपदसमाहारे च इति सूत्रेण समासः। अनन्तरम् एकादेशस्य अन्तवद्भावात् बहुच पूर्वपदं यद् भवति तस्मात् अत्र ठच् प्रत्ययः वर्तते, तेन द्वादशान्निकः इति तत्र सिद्ध्यते। पूर्वपदोत्तरपदयोः एकादेशः। अस्य एकादेशः पूर्वपदस्य उत्तरपदस्य अत्र एकादेशः भवति। पूर्वस्य अन्तवद् भवति। पूर्वस्य द्वादशान्यिकः अत्र द्वादश इति पृथक्, आन्यिकः इति पृथक्। पूर्वपदयोः अत्र एकादेशः, तो पूर्वस्य अन्तवद् भवति। यथा शक्येत कर्तुं बहुच पूर्वपदात् ठज् भवति इति। किं तर्हि स्यात्? यत्र कृतेपि एकादेशे बहुच पूर्वपदं भवति, यथा अत्र त्रयोदशान्निकः। त्रयोदशान्निकः इत्यत्र पूर्वोत्तरपदयोः एकादेशः पूर्वान्तवत् भवति। पूर्वपदयोः यः एकादेशः स पूर्वस्यान्तवत् भवति।
यथा शक्येत कर्तुं बहुपूर्वात् पदात् ठज् भवति। किं तर्हि स्यात्? किमर्थं स्यात्? यत्र कृतेपि एकादशे बहुपूर्वपदं भवति। एकादशे कृतेपि बहुपूर्वं भवति। यथा त्रयोदशान्निकः अत्र वर्तते। त्रयोदशान्निकः इत्यत्र त्रयोदश इति शब्दः, आन्निकः इति शब्दः उभयो अत्र कार्यं जायते। तो त्रयोदशान्निकः इत्यत्र अत्र किं भवति? त्रयोदश इति शब्दस्य दशान्निक इत्यत्र दशान्य शब्दस्य समासे कृते सति अत्र ठच् प्रत्यये कृते त्रयोदशान्निकः इति रूपं जायते। अतएव अत्र कथयति तत्र आश्रयिष्यते। अब यत्र कृतेपि एकादेशे बहुपूर्वपदं भवति इत्यस्य किं तात्पर्यं वर्तते? सांप्रतिक सद्भावे भूतपूर्वगत्याश्रयणस्य अयुक्तत्वात्। अर्थात यदा सांप्रतिकं यत् कार्यं वर्तते तदा भूतपूर्वगत्याश्रयणस्य अयुक्तत्वं वर्तते। अर्थात तादृशं स्वरूपं नाश्रयणीयम् इत्यर्थः। अग्रे तावत् अत्रोच्यते प्रत्ययैकादेशः पूर्वविधौ। अर्थात प्रत्ययैकादेशः पूर्वविधौ प्रयोजनम्। प्रत्ययस्य यः एकादेशः तत्र पूर्वविधौ प्रयोजनं वर्तते। कीदृशं पूर्वविधौ प्रयोजनं वर्तते? अत्र उदाहरणं दत्तमस्ति, मधु पिबन्ति। अत्र यः अयम् एकादेशः शीतशितोः एकादेशः, शीतः अन्तवद् भवति। यथा शक्येत कर्तुं शीतीति पिबादेशः, शीत परे पिबादेशः भवति। यथा अत्र प्रयोजनं वर्तते पिबति इत्यत्र पा धातुः पापानि इति धातुः, तस्मात् लट् लकारः। तत्र प्रथम पुरुषस्य एकत्वविवक्षाम् एकवचने ति इति प्रत्ययः। तस्य सार्वधातुक संज्ञायां जातायां कर्तरि शप इति सूत्रेण शप विकरणे अनुबंधलोपे सति पा अ ति इत्यवस्था जायते। अत्र अ इति षित् प्रत्ययः। अतएव तस्य सार्वधातुका संज्ञा भवति तिङ् षित् सार्वधातुकम् इति सूत्रेण। सार्वधातुक संज्ञायां जातायां पा इत्यस्य स्थाने पाघ्रात्मा इत्यादि सूत्रेण अत्र पीब इति आदेशः भवति। तेन पीब आति इति जायते। पीब इत्यत्र पीब प्लस आ प्लस ति अर्थात पीव इत्यत्र अ इत्यत्र अत्र अतो गुणे इति पररूपे सति पीबति इति भवति। एवं तत्र स्थितिरस्ति। अत्र शीतशितोः अयम् एकादेशः शीतः अन्तवद् भवति। यथा शक्येत कर्तुं शीतीति पिबादेशः। क्व तर्हि स्यात्? यत्र एकादेशः न भवति तत्र पिबति इति स्यात्। यत्र एकादेशः भवति तत्र तु न स्यात्, यतोहि शीत् परत्वमेव न भवितुमर्हेत्। अतएव अत्र कथयति पा आसन्ति इति स्थिते अंतरंगत्वात् एकादेशे कृते अत्र पिबादेशो न प्राप्नोति। अर्थात अ अंत इत्यत्र यदा पररूपः क्रियते तर्हि षित् परत्वाभावात् पा इत्यस्थाने पिबादेशः न भवितुमर्हति। शीतं प्रति अंतवद्भावात् तत्र प्रकृतित्वं जायते, तदा कार्यं जायते। तर्हि एतत् कार्यं कथं भवितुमर्हति? यतोहि वारादाङ्गं बलीयः इति रीत्या वर्णकार्यात् अपेक्षा अत्र अंगकार्यं बलवत् भवति। अतः अत्र कार्यं स्यात्। तदा उच्यते अत्र कैयटः कथयति वारणादाङ्गम् इति अनाश्रित्य इदम् उक्तम्। वारणादाङ्गं बलीयः इति
परिभाषाम् अनाश्रित्य एतत् कथनं वर्तते। अस्तु तावत् अग्रिमं वार्तिकं भवति वैभक्तस्य णत्वे, अर्थात् वैभक्तस्य णत्वे प्रयोजनं वर्तते तस्य क्षीरपेण सुरापेण। क्षीरप शब्दात् टाप् प्रत्ययः, सुराप शब्दात् टाप् प्रत्ययः, तस्य इन इति आदेशः भवति टाङ्गस्य गसामिनास्याः मूले णत्वे सदि क्षीरपेण इति वदायते। अत्र यदा एकादेशः भवति तदा अत्र उत्तरपदस्य नकारस्य अभावात् अत्र नकारः न भवति। अतएव तादृशं परिकल्पनं करणीयं यथा एकादेश शक्यो कर्तुं शक्य इति स्यात्। तो एवं एतस्य विषये चिन्तनं वर्तते। वैभक्तस्य णत्वे प्रयोग क्षीरपेण सुरापेण उत्तरपद विभक्त्योः एकादेशः इति उत्तरपदस्य अन्तवत् भवति यथा शक्येत कर्तुं। यदा एवं क्रियते तदा पूर्वपदस्यापि स्थितिः पृथक् भवति, उत्तरपदस्यापि स्थितिः पृथक् भवति। तदा उत्तरपदस्थस्य नकारस्य अत्र णत्वं भवति पूर्वपदस्थात् निमित्तात् परस्य। अतएव एकाच्युत्तरपदे णो भवति। क्व तर्हि स्यात् यत्र एकादेशः न भवति क्षीरपाणां सुरापाणां तत्र तु स्यात्। यत्र एकादेशः भवति तत्र न भवितुमर्हेत् अन्तादिवत् भावाभावात्। अतः अन्तादिवत् भावः स्वीक्रियते इति तात्पर्यम्। अदस ईत्वत्वे अदसोसेर् धातु दोमा इति सूत्रेण ह्रस्वस्थाने ह्रस्वकारः, दीर्घस्य स्थाने दीर्घ ईकारः इति भवति। तत्र उच्यते अदस ईत्वत्वे, अदस ईत्वत्वे प्रयोजनम्। अमी अत्र अमी आसते, अमु अत्र अमु आसाते। अदस अदसोसेर् धातु इति सूत्रेण ह्रस्वस्य स्थाने जय श्री राम ह्रस्व उकारः दकारस्य च मकारः भवति। दीर्घस्य स्थाने दीर्घः ऊकारः मकादकारस्य मकारस्य भवति इति तत्र तात्पर्यं कथितमस्ति। अमी अत्र अमी इत्यत्र यतोहि तत्र अदशब्दात् यदा जस् विभक्ति भवति, जशः शीतिनेन शीति आदेशः अदस्यते तदादीनाम् अत्वे अतोगणित पररूपे अद इ इत्यवस्थायां यदा अत्र आद्गुणः इति सूत्रेण गुणः ए भवति तदा अदे इति रूपं निष्पद्यते। तत्रैव अदसोसेर् धातोः ईद् अत्र एत ईत् इत्यनेन एकारस्य ईत्वे अत्र अमीति रूपं सिद्ध्यति। यतोहि अत्र यदा अदे इति निष्पद्यते तदा एत ईद बहुवचने इति सूत्रेण अदघटकस्य दकारस्य दगदात् परस्य एतः ईत भवति, दकारस्य च मकारः भवति। अनेनैव सूत्रेण तेन अमी इति रूपं निष्पद्यते। अमु इत्यत्र यदा
अद औ इति रूपं भवति वृद्धौ सत्याम् अदौ इति रूपं जायते तत्र तु अदसो सेर् दादु दोमः इति सूत्रेणैव अत्र दकार घटकस्य अकार तत्र अदौ इत्यत्र औकारस्य दीर्घस्य ईत्वे दकारस्य यत्वे मत्वे क्षमता मत्वे तत्र अमू इति रूपं निष्पद्यते तो अमी आसते अमू आसाते अत्र अदस् विभक्त्योः एकादेशः अदसः अन्तवत् भवति यथा शक्येत कर्तुम् अदसो से दादोमः इति एत उत बहुवचने इति वा सूत्रं वर्तते किमत्र करणीयम् इति प्रश्नः जायते तदा उच्यते कः तर्हि स्यात् अर्थात कस्य निष्पत्तिर्भवति कस्य सिद्धिर्जायते अनयोः स्वीकारे तदा उच्यते यदा अदसो सेर् दादोमः इति सूत्रं स्वीक्रियते तदा अमीभिः इति सिद्ध्यति एत ईत् बहुवचने इत्यनेन अत्र इत्ते सति एवं अमूभ्याम् इति अदसो सेर् दादोमः उत्वे दीर्घ उत्वे कृते सति यत् सिद्ध्यति यतोहि अदशः त्यदाद्यत्वम् अर्थात् अदसः सकारस्य त्यदादिनाम् इति सूत्रेण अत्वं भवति अतो गुणे इति सूत्रेण पररूपे सति जशासि इति याद् गुणः अदैत्यवस्थायाम् उत्तमत्वे अमीति रूपं सिद्ध्यति अदौ इत्यवस्थायाम् उत्तमत्वे सति अमु इति रूपं निष्पद्यते क्व तर्हि अर्थात अदस इति पंचम्याश्रयस्य आश्रयिष्यते तदा तस्य निर्णयः भवति कथं भवति इति प्रश्नः जायते तस्य समाधानमस्ति अत्र अदसो सेर् दादोमः इति सूत्रेण अत्र उत्तमत्वस्य कृते उत्वे मत्वे च कृते अत्र अमूभ्याम् इति सिद्ध्यति अत्र दादु दोमः इत्यस्यापि एतद्वचने इत्यत्र अनुवृत्तेः सत्त्वात् अत्रापि किं भवति यत् अमी इत्यत्र यामीभिः इत्यत्र एतद् बहुवचने इति सूत्रेण अत्र ईत्वे मत्वे च कृते सति अमीभिः अमीभ्याम् एवम् असो सेर् दादुमः इति सूत्रेण एतत् कार्ये कृते सति तत्र अमु इति सिद्ध्यति एवं तत्र यद् मुख्यं प्रयोजनं वर्तते तदस्ति यत् अत्र किं जायते तर्हि अदस् विभक्त्योः एकादेशे अदसः अन्तवद् भवति यदा अदवद् भवति तदा अदसो सादिर्दोमः इति सूत्रेण एतद् द्विवचने इति सूत्रेण च कार्यकृते सति न कश्चन दोषः जायते क्व तर्हि स्यात् यत्र एकादेशः न भवति अमीभिः अमूभ्याम् अत्र स्यात् अन्यत्र न भवितुमर्हेत् एतदर्थम् अत्र कार्यं क्रियते अग्रे किं प्रयोजनमस्ति स्वरितत्वे प्रयोजनं स्वरित विधानाय यथा कार्या हार्या अत्र ति ददित्योः एकादेशः तितो अन्तवत् भवति अर्थात् अत्र क्री धातोः ह्री धातोः अत्र ण्यत् प्रत्ययः ण्यत् प्रत्ययः तित् भवति तो तित् अतितोः एकादेशः तितः अस्तित्वम् अन्तवत् भवति एवं रूपेण अत्र विचारितव्यं यथा शक्येत कर्तुं तेन किं भवति अग्रे तित् स्वरित इति सूत्रेण स्वरितत्वं जायते क्व तर्हि स्यात् यत्र एकादेशः न भवति कार्याहार्यः तत्र तु भवति अन्यत्र तादृशं प्रयोजनम् एतस्य नास्ति अतः अत्र कार्यविधानाय अत्र
पूर्ववद्भाव विधानाय एतत् सूत्रम् आवश्यकम् इति अनेन प्रतिपादितम्। अग्रे तावत् स्वरितत्व विषये कीदृशः निर्णयः कीदृशः विचारः इति विषये वयम् आगामिनि दिने अत्र विचारं कुर्मः। अद्य अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारत।